अद्य कक्षायाः प्रायः वन्दना तु अभवत् एव, भवन्तः न श्रुतवन्तः अन्तर्जालीयसमस्याकारणात्। तर्हि अद्य अस्माकं परिचयः भवेत्। ये नवीनाः सन्ति तैः साकमपि अथवा ये पुरातनाः सन्ति एकवारं सर्वैः साकं परिचयः भवेत्। तदर्थं वयम् एकवारं स्वपरिचयं वदामः। तत्र नाम काम इत्युक्ते कार्यं किं कुर्वन्ति, पठन्ति पाठयन्ति वा, कुतः सन्ति, अन्तिमा शिक्षा, एतावदेव। सर्वप्रथमम् अहमेव। नमो नमः। मम नाम गोपालकृष्णमिश्रः। अहम् उत्तरप्रदेशसंस्कृतसंस्थानस्य प्रशिक्षकः अस्मि। उत्तरप्रदेशतः अस्मि, प्रयागराजस्य उत्तरप्रदेशतः अस्मि। अन्ये कृपया क्रमशः हस्तम् उत्थापयन्तु। सर्वप्रथमं शशाङ्क महोदय। नमो नमः महोदय। सर्वेभ्यो नमो नमः। मम नाम शशाङ्कः शुभङ्गः। अहं पटना नगरे निवसामि। अहं निजी व्यवसायं करोमि। अस्तु, पर्याप्तम्। धन्यवादः महोदय। अस्तु, अनुष्ठा वर्मा। महोदय जी, नमो नमः। सुप्रभातम। मम नाम अनुष्ठा वर्मा। प्रयागराजे एव निवसति। एकस्मिन् छात्रा अस्ति। मम लघु लघु वाक्यानि भवन्तः वदिष्यन्ति, तदा दोषः न भविष्यति। मम नाम अनुष्ठा वर्मा। अहं छात्रा अस्मि। अहं प्रयागराजे निवसामि। तावदेव वरम्। चलतु। अस्तु, अग्रे मीना महोदया। नमो नमः। मम नाम मीना शाह। अहं पाण्डिचेरीतः। अहं शिक्षिका अस्मि। धन्यवाद। अस्तु, विश्वामित्र महला महोदय। शीघ्रं येन प्रथमे दिवसे किञ्चित् विलम्बः भवति, अनन्तरम् अन्ये आनन्दः आगमिष्यति इति भवन्तः अनुभविष्यन्ति। विश्वामित्र महोदय। अस्तु, पार्वती पाण्डे महोदया। नमो नमः। परिचयं वदतु एकवारं। मम नाम विश्वामित्रः। अहम् ओडिसातः आगच्छामि। अहं स्नातकोत्तरं संस्कृते अकरवम्। अस्तु, पार्वती महोदया। मम नाम पार्वती पाण्डे अस्ति। अहं वाराणसी नगरे निवसामि। मम शिक्षा MA BEd। अस्तु, मान्वी अदिति महोदया। नमो नमः महोदय। अहं मानवी अस्मि। अहं जमशेदपुर नगरतः आगच्छामि। इदानीं शिक्षणार्थे अहं सोमनाथ नगरे अस्मि। अस्तु, चौरलता महाराणा। नमो नमः महोदय। मम नाम चारुलता महाराणा अस्मि। अहम् ओडिस्सा राज्ये निवसामि। अहं छात्रा अस्मि। अस्तु, लता देसाई महोदया। नमो नमः। मम नाम लता देसाई। अहं गुजराततः। अहम् आर्किटेक्ट् इंटीरियर डिजाइनर अस्मि। अस्तु, अनेन परिचयेन यदा कस्यापि कोऽपि कार्यं भवति, किमपि कार्यं, तदा साहाय्यं स्वीकर्तुं शक्नुमः। आर्किटेक्ट् महोदय अस्ति न? अस्तु, शोभनम्। हर्षदा भाङ्ग्ले महोदय अथवा महोदया। सर्वेभ्यो नमो नमः। अहं हर्षदा बंगाळे अस्मि। अहं गृहिणी अस्मि। अस्तु, कुत्र निवसति? अहं जलगांव नगरे वसामि। वसामि वसामि स्म।
अस्तु। वसामि। आशुतोष महोदय, आशुतोष श्रीवास्तव। मन्ये इदानीं देव्याः कालः चलति न मातुः, तदर्थं नवरात्रकालः, अतः आशुतोष तु मौढर्दानी शंकर महोदयः न वदिष्यति। शिक्षा नायक। नमो नमः सर्वेभ्यः। मम नाम शिक्षा नायकः अस्ति। अहं सागर नगरे निवसामि। अहं स्नातकस्य अन्तिमवर्षे पठामि। अस्तु। मयूरी पाटिल महोदया। मयूरी महोदया। नमो नमः। अहं महाराष्ट्रराज्यस्य वाम्भोरीनगरे वसामि। अस्तु। किं करोति महोदय? अध्ययनम् अथवा? अहं सन्यासी। किम्? अहं सन्यासी म्हणजे मी सन्यासी आहे। मैं सन्यासी हूँ। अच्छा, सन्यास भवती सन्यासिनी। अस्तु अस्तु। प्रतिभा महानुभव महोदय। नमो नमः। अस्मि लोनारनगरे वसामि। अहं छात्रा अस्मि। अस्तु। धापू चौधरी। सर्वेषां क्रमः आगमिष्यति, यतः भवतां हस्तः तत्रैव भवेत्। नाम उच्चारयामि चेत् शीघ्रमेव वदन्तु। नमो नमः सर्वेभ्यः। नाम अहं राजस्थानतः अस्मि। अहं छात्रा। अस्तु। आनंद कुमारी कैप्टन महोदया। नमो नमः महोदय। मम नाम आनंद कुमारी कैप्टन अस्मि। अहं गुजरात राज्ये करमसद नगरे निवसामि। अहं महाविद्यालये अध्यापकः अस्मि। मम अन्तिमा शिक्षा विद्यावाचस्पतिः अस्ति। मम नाम यदि योजयति चेत् तत्र अस्ति न, अहं तदा अस्मि। आम् जी महोदय। शोभनम्। अध्यापकः स्थाने भवती तु असिस्टेंट प्रोफेसर, अतः प्राध्यापिका अथवा तत्र भवती उक्तं वक्तुं शक्नोति सहायकाचार्या। आम् महोदय, धन्यवादः। अस्तु। GS चौधरी महोदय। हरि ओम। नमो नमः। मम नाम गौरी शंकरः। सम्प्रति अहं पाटलिपुत्र नगरे निवसामि। अत्र एव केन्द्रीय विद्यालये एव अध्यापकः अस्मि। धन्यवादः। नमो नमः। स्वागतम्। ऋषिराजः। सर्वेभ्यः नमो नमः। मम नाम ऋषिराजः अस्ति। अहं 9वी कक्षायां पठामि। शशिकला शाप्रे महोदय। नमो नमः महोदय। सर्वेभ्यो नमो नमः। मम नाम शशिकला सप्रे अस्ति। अहं पुणे नगरे निवसामि। अहं संस्कृतं पठामि, तथा च संस्कृतभारत्याः बालकेन्द्रं चालयामि। सरला सुगमा परीक्षायाः कृते अपि पाठयामि। सम्यक्। धन्यवादः महोदय। उत्तमं। भवत्याः अपि साहाय्यं यदि शक्यते चेत् स्वीकुर्मः वयम्। इंदिरा कृष्णन महोदय। नमो नमः सर्वेभ्यः। अहं केरलराज्ये निवसामि। इंदिरा कृष्णकुमारः। केरलराज्ये निवसामि। केन्द्र सर्वकारतः रिटैर्ड् अभवम्। रिटैर्मेण्ट् अनन्तरं संस्कृतभारत्या पाठ्यक्रमे कर्नाटक यूनिवर्सिटी साहित्य पाठ्यक्रमे किञ्चित् संस्कृतं पठितवती। इदानीं CSU मध्ये छात्रा अस्मि।
मातामही अस्मि, गृहिणी अस्मि, तावदेव महोदय। सम्यक् शोभनं भवती तु विस्तृतं परिचयम् उक्तवती आम् उत्तमं रिटैर्ड् स्थाने सेवानिवृत्ता इति वदति चेत् इतोपि वरम् सेवानिवृत्त आं महोदय, सेवानिवृत्त आं महोदय। अथवा तत्र भूतपूर्वम् इति योजयित्वा न अथवा एकं चर इति योजयित्वा भूतपूर्वे चरट् भूतपूर्व इति योजयन्तु अथवा चर न तु यस्मिन् यथा आचार्य चर तु यस्मिन् पदे आसन् तस्मिन् चर इति योजयित्वा अथवा भूतपूर्वः इति योजयित्वा तत्र वयं सेवानिवृत्तम् इति वक्तुं शक्नुमः। रतन झा महोदय। सर्वेभ्यो नमो नमः। मम नाम रतन झा अस्ति। हम कामेश्वर सिंह संस्कृत विश्वविद्यालय दरभंगा बिहार अंतर्गते स्नातकोत्तर वेद विभागस्य छात्रः अस्मि। अस्तु। वीरेंद्र पांडे महोदय। वीरेंद्र पांडे महोदय। सीमा पटेल महोदया। महोदय नमो नमः महोदय। मम नाम सीमा पटेल अस्ति। अहं प्रयागराज नगरे निवासामि। अहं बीएड द्वितीय सेमेस्टर छात्रा अस्मि। धन्यवाद। अस्ति न अस्मि। हाँ वीरेंद्र महोदय। नमो नमः महोदय। महोदय मम नाम वीरेन्द्र कुमार पांडे। सद्य अहं वाहनं चालयितुं तर्हि अहं वार्ता कर्तुं न शक्नोमि। अस्तु पर्याप्तं धन्यवादः। न करोतु भवान्। उत्कर्ष तिवारी महोदय। नमो नमः श्रीमान। अहम् उत्तर प्रदेशस्य लखनऊ नगरे निवसामि। अहम् एकः छात्रः अस्मि। अस्तु शोभनं। बिट्टू कुमार महोदय। नमो नमः सर्वेभ्यो नमो नमः। मम नाम बिट्टू कुमार। अहं बिहार राज्य निवसामि। नव नालंदा महाविहार विद्यालय स्नातकोत्तर संस्कृत विभाग छात्र अस्मि। शोभनम्। श्रीवास्तव दिग्विजय राज। नमो नमः। मम नाम श्रीवास्तव दिग्विजय अस्मि। अहं स्नातकोत्तर अंतिम वर्षे छात्र अस्मि। कुत्र निवसति? अहं मोतिहारी नगरे वसामि। सम्यक्। अहं वदति चेत् तदा अस्मि। अहं दिग्विजयराजः अस्मि अथवा मम नाम वदति तदा अस्ति। मम नाम दिग्विजयराजः अस्ति। वीरेंद्र महोदय कृपया म्यूट करोतु। अस्तु। अंकित दुबे महोदय। अन्यः कश्चित् यः कोऽपि अवशिष्टः अस्ति चेत् वदेत्। कोई अवशिष्ट है? नमो नमः गुरुजी। अहं मम नाम सपना अस्ति। अहं गुजरात राज्ये वडोदरा नगरे निवसामि। अहं गृहिणी अस्मि। गृहिणी अस्ति। शोभनं। चलतु। लीला अंबरखाणे महोदय। सर्वेभ्यो नमो नमः। मम नाम लीला अंबरखाणे। सम्प्रति अहम् उत्तर प्रदेशे लखनऊ नगरे निवसामि। अहं वैद्यः अस्मि। अस्तु शोभनम्। उत्तमम्। इदानीं कक्षा प्रथमे दिवसे किञ्चित् मम कक्षायां भवताम् अनुभूतिः भवितुं शक्नोति। किमर्थम् आगतवान् अत्र परिचयः कारयति एवमेव तु अनेन सर्वैः साकं परिचयः भवति। अनन्तरं मम कृतेपि समस्या न भवति न तु भवतां कृते न। द्वितीयं केचन नियमाः सन्ति। प्रथमे दिवसे तु मम कक्षा न्यूना एव चलति किन्तु अन्येषाम् अपेक्षया
मन्ये न्यूना यतोहि अन्येषां तु न दृष्टवान्, प्रायः पाठयन्ति एव। तु केचन नियमाः सन्ति। प्रथमः नियमः यत् नाम भवन्तः यदि प्रमाणपत्रम् इच्छन्ति चेत् न्यूनातिन्यूनं 20 दिवसेषु 14 दिवसात्मका उपस्थितिः अनिवार्या। हाँ, एषः द्वितीयः नियमः आसीत्। यतोहि अहं पूर्वं कृतवान् चेत् मम दोषः। प्रथमः नियमः यत् अनावश्यकं भवन्तः अनम्यूट् कृत्वा ध्वनिं न उत्पादयन्तु, अयमस्ति प्रथमः नियमः। अनावश्यक रूप से यदि कार्य नहीं है तो आपको बोलने की आवश्यकता नहीं है। यदि अहम नाम स्वीकरोमि चेत यस्य नाम स्वीकरोमि स एव वदिष्यति, जिसका नाम लूंगा वही बोलेंगे। यदि नाम न स्वीकरोमि वदन्तु, अथवा सर्वेभ्यः अस्ति चेत सर्वे वक्तुं शक्नुवन्ति। जब किसी का नाम नहीं लूंगा तो सभी बोल सकते हैं। ये प्रथम स्तरं न कृतवन्तः इतः पूर्वं, तेषां कृते अहम् अन्यस्याः कक्षायाः लिंक प्रेषयामि, ते तत्रापि पठन्तु यथा समयम्। अपने समय अपना बता देंगे, आप अपने समय के अनुसार मैं उनको लिंक भेज दूंगा या समूह में ही भेज दूंगा। तो आप अपने समय के अनुसार एक बार प्रथम स्तर की भी कक्षा कर सकते हैं। नहीं तो हमारे YouTube पर हमारी ही कक्षा का लिंक है, आज भेज देंगे। जो पहली बार आ रहे हैं तो पढ़ सकते हैं, कोई बाध्यता नहीं है कि मैं अपना प्रचार कर रहा हूँ। मैं केवल इसलिए कि यदि उनकी कक्षा में आपको नहीं समझ में आता है, नहीं अच्छा लगता है, तो आप स्वेच्छा से पढ़ सकते हैं, अन्य लोगों की कक्षा भी कर सकते हैं। अत्र बाध्यता नास्ति। ममैव कक्षां कुर्वन्तु इति कापि अत्र बाध्यता न भवति। अन्येषामपि कक्षां कर्तुं शक्नुवन्ति यथा समयम्। कक्षायाः समयः तु अयमेव न। 5 निमेष कृपया पूर्वम् आगच्छन्तु, येन समयेन कक्षा आरम्भः भवेत्। द्वितीयम् अन्ये के नियमाः सन्ति, एक बारं पश्यामि। हाँ, तो प्रमाण पत्र के लिए आपको कम से कम 14 दिन की उपस्थिति आवश्यक है। ऑनलाइन ये रजिस्टर होता है, इसलिए आपको कोई किसी कारणवश किसी एक दिन हो सकता है ना हो। यदि कोई आपका कारण उचित है, 1-2 दिन नहीं आए हैं और प्रतिदिन वैसे आते हैं, तो उपस्थिति के विषय में विचार किया जा सकता है। परीक्षा के दिन आपकी उपस्थिति, परीक्षा नहीं देंगे तो इस पर कोई प्रमाण पत्र मैं नहीं भेजता हूँ, ये संस्थान के द्वारा भेजा जाता है। अंतिम दिन परीक्षा होगी। परीक्षायां यदा भवन्तः उत्तीर्णाः भविष्यन्ति तदा प्रमाणपत्रं प्राप्स्यन्ति। ये न प्राप्स्यन्ति तदा ते 1 मासात् परं, ततः पूर्वं न चिन्तयन्तु, ततः परमेव संदेशं प्रेषयन्तु। तत्र नाम, कक्षा, पितुः नाम, ईमेल, दूरवाणी संख्या, कक्षायाः मासः, स्तरः इत्यादिकं लिखित्वा प्रेषयन्तु। अहं संस्थानाय प्रेषयिष्यामि। तो इदानीं तु एतावदेव। एका महोदया इतोपि आगता। महोदयायाः परिचयं ज्ञात्वा वयम् आरम्भं कुर्मः। सुरभि महोदया, एकवारं परिचयं वदतु। महोदय, मम नाम सुरभि पाण्डे, अहं प्रयागराजतः। इदानीं राज अपि योजयतु। अच्छा, प्रयागराजतः अस्मि। महोदय, योजयतु तो सर्वे आगच्छति न। तः इति योजनेन तत्र स्थानस् प्रयागराज से हूँ न, अतः तसिल प्रत्ययं योजयित्वा पञ्चमी विभक्तिं कर्तुं शक्नुमः। किन्तु मैं प्रयागराज से, तु अनेन कार्यं न भवति न। अच्छा, मम नाम सुरभि पाण्डे, अहं प्रयागराजे निवसामि। सम्यक् वा? प्रयागराजे निवसामि अथवा प्रयागराजतः अस्मि, द्वयमपि समीचीनं। कथनस्य आशयः वाक्यं पूर्णं स्यात्। द्वितीयं पाण्डेय, स्त्रीलिङ्गे पाण्डेय, पुल्लिङ्गे पाण्डेयः। पाण्डे इति वदति चेत् हिन्दी शब्दः, अत्र संस्कृतपदं नास्ति। चलतु, अनेन परिचयं वदन्ति तदैव तु भवतां या त्रुटिः अस्ति तां त्रुटिं निवारयितुं शक्नुमः। अस्तु, अद्य एतावदेव। चलामः तर्हि।
सर्वप्रथमं या कापि भाषा भवति तत्र भवति वर्णमाला। ततः किमर्थम् आरम्भः भवति? या कापि भाषा भवति तस्याः भाषायाः एका वर्णमाला भवति। तु वयं संस्कृतं पठामः, अतः संस्कृतस्य अपि एका वर्णमाला अस्ति। तर्हि भवतां प्रश्नः भवितुं शक्नोति महोदय, वर्णमाला का? वर्णमाला इत्युक्ते वर्णानां समूहः। माला, माला नाम समूहः। यदि माला इति रूढ शब्दः अभवत् पुष्पमाला विषये, पुष्पाणां माला इति पुष्पमाला, किन्तु अधिकाधिकमालायाः प्रयोगः तस्मिन् अर्थे एव भवति, माला दे दीजिए न। तो तदर्थमेव अत्र किमस्ति, वर्णानां समूहः वर्णमाला, तथैव तत्र पुष्पाणां समूहः पुष्पमाला। रूढ अभवत्, अतः माला यथा तैलम् इति भवति न, तिलस्य इति भवति तैलं, किन्तु इदानीं सरसपस्य भवतु अथवा अन्यस्य कस्यापि भवतु, सर्वं तैलम् एव उच्यते। यथा निर्मा अस्ति, तु निर्मा एक ब्रांड आसीत्, ततः परम् अत्र बहवः उत्पादकाः आगताः, किन्तु नाम प्रायः निर्मा एव वदन्ति। तु तथैव अत्र अस्ति, वर्णानां समूहः इति वर्णमाला। वर्णाः के? वर्णाः नाम यस्य क्षरणं न भवति, कस्यापि वर्णस्य अथवा अक्षरस्य या सर्वतमा सूक्ष्मतमा या इकाई भवति सः भवति वर्णः। तो वर्णस्य द्वौ भेदौ स्तः, स्वराः व्यञ्जनानि। नाम हिन्द्या आंग्ले पश्यामः चेत् वोवेल कॉन्सोनेंट, स्वराः के व्यञ्जनानि कानि, इतस्मिन् विषये अधुना वयं चिन्तनं कुर्मः। ध्वनिः मम सम्यक् गच्छति? यदि मध्ये कापि समस्या भवति चेत् भवन्तः सूचयितुं शक्नुवन्ति। स्वराः के? स्वयं राजन्ते इति स्वराः। कक्षायाः माध्यमः संस्कृतमेव भविष्यति। यदि कस्यापि कोऽपि प्रश्नः अस्ति चेत् अनन्तरं यदि विषयसम्बन्धितः अस्ति चेत् यावत् पाठितवान् ततः परं वक्तुं शक्नोति। विषयेण सम्बन्धः नास्ति चेत् अन्ते, कक्षायाः अन्ते, यदा कक्षायाः समाप्तिर्भवति ततः परं भवन्तः प्रष्टुं शक्नुवन्ति। स्वराः नाम के? स्वयं राजन्ते इति स्वराः। यथा राजा भवति, तस्य शासनं भवति स्वयमेव भवति, नाम संविधानम् अथवा तस्य शासनपद्धतिः तु निर्धारिता भवति, निश्चिता भवति। तथापि यदि राजा वदति एतस्मै एतद् दण्डं दातव्यं तर्हि दातव्यं। यथा अस्माकं राष्ट्रपतेः तत्र अस्ति, यदि राष्ट्रपतिः वदति अस्मै मृत्युदण्डः न दातव्यः तर्हि मृत्युदण्डं सः न प्राप्नोति, न क्षमायाचना इत्यस्य कृते गच्छन्ति। तु तथैव अत्र स्वयं राजन्ते इति स्वराः। यस्य शासनं स्वयमेव भवति इत्युक्ते उच्चारणं, यस्य वर्णस्य उच्चारणं स्वयमेव भवति, तत्र अन्यस्य वर्णस्य सहायतां न स्वीकरोति। अन्येन वर्णेन सहायता न स्वीक्रियते, तदा स्वरः इति उच्यते। अनन्तरं व्यञ्जनानि कानि? तो यदि स्वराः स्वयं उच्यन्ते तर्हि व्यञ्जनानि स्वयम् इत्युक्ते एतेषाम् उच्चारणं स्वयमेव न भविष्यति। व्यञ्ज्यन्ते एभिरिति व्यञ्जनानि। येषां वर्णानाम् उच्चारणम् एभिः स्वरैः उच्चारणं भवति, स्वराणां सहायतया भवति, तानि भवन्ति व्यञ्जनानि। इदानीं स्वराणां मूलरूपेण पश्यामश्चेत् अत्र सामान्य पद्धतिः अस्ति। लौकिक संस्कृत साहित्य विषये अत्र वदति। अत्र यदि पश्यामः, लौकिक संस्कृत साहित्यं भवति,
पाणिनीय व्याकरणानुसारं वर्णाः भवन्ति, पाणिनीय शिक्षानुसारं वर्णाः भवन्ति न, अष्टाध्यायानुसारं भिन्नवर्णाः, पाणिनीय शिक्षायाः अनुसारं भिन्नवर्णाः। तु अत्र लौकिक संस्कृत साहित्ये कति वर्णाः भवन्ति इति स्वराः 13। कति स्वराः भवन्ति वदन्तु भवन्तः। 13 स्वराः। 13। यदि प्रश्नः आगच्छति, अन्तिमे परीक्षायाम् आगमिष्यति, लौकिक संस्कृत साहित्ये कति स्वराः भवन्ति, किं वदिष्यन्ति? लौकिक संस्कृत साहित्ये 13 स्वराः सन्ति। अस्तु, इदानीम् एकवारं वयम् उच्चारयामः। ओ आ ई ई उ ऊ री री ली ए आए ओ औ। तु एते 13 स्वराः अभवन्। अ आ ई उ ऊ री री ली ए ऐ ओ औ। अत्र हिन्द्यानुसारं लिखितम् अस्ति, प्रायः संस्कृते भवति ए ओ ऐ औ इति। यतोहि लौकिक संस्कृत साहित्ये अस्ति तु तस्मिन् एवमेव कदाचित् लिखन्ति। अग्रे चलामः। एतेषामपि विभागः भवति। कः विभागः इति वयं पश्यामः। वर्णाः स्वराः तत्र 13, व्यञ्जनानि भवन्ति 33। कति व्यञ्जनानि भवन्ति? 33। कति व्यञ्जनानि भवन्ति? 33। अत्र स्वराणां पश्यामः चेत् मुख्यरूपेण ह्रस्वस्वराः, दीर्घस्वराः। लौकिक संस्कृत साहित्ये, लौकिक संस्कृत साहित्यस्य इदानीं वार्ता चलति न, पाणिनीय शिक्षानुसारम् अथवा अष्टाध्यायानुसारम् अग्रे पठिष्यामः, तदर्थमेव अत्र बोधयामि। लौकिक संस्कृत साहित्ये ह्रस्वस्वराः, दीर्घस्वराः। तत्र व्यञ्जनानां भेदद्वयं वर्गीयाणि अवर्गीयाणि। वर्गीयाणि इत्युक्ते वर्गे तत्र निर्धारिताः भवन्ति, अवर्गीयाणि वर्गतः भिन्नाः वर्णाः। तस्मिन् अवर्गीय वर्गेषु पश्यामश्चेत् अन्तस्थाः वर्णाः उष्माणः, 4 अन्तस्थाः, 4 उष्माणः। इदानीं विस्तरेण वयम् अत्र पश्यामः। ह्रस्वस्वराः, दीर्घस्वराः लौकिक संस्कृत साहित्ये भेदद्वयं भवति। 5 ह्रस्वस्वराः भवन्ति, 8 दीर्घस्वराः। तर्हि उच्चारयन्तु। अ ई उ री री। एते 5 ह्रस्वस्वराः भवन्ति। स्वराणाम् उच्चारणं कुर्मः। आ ई उ री ए ऐ ओ औ। अत्र किमस्ति? 5 ह्रस्वस्वराः भवन्ति। आ इ उ री ली। अनन्तरं दीर्घस्वराः आ इ उ री ए ओ ऐ औ। अत्र पश्यामः चेत् मूलस्वराः यदि पृच्छन्ति चेत् 5, अथवा मूल ह्रस्वस्वराः 5। दीर्घस्वराणां भेदद्वयं भवति। एकः सामान्य दीर्घस्वराः तथा च संयुक्त दीर्घस्वराः। मूल दीर्घस्वराः इत्युक्ते आ इ उ री एतेषां दीर्घः भवति, दीर्घवर्णः।
अनन्तरं संयुक्त दीर्घस्वराः एते ए ओ ऐ औ एते चत्वारः। यदि प्रश्नः आगच्छति संयुक्त दीर्घस्वराः कति भवन्ति? संयुक्त दीर्घस्वराः स्वराः चत्वारः। चलन्तु अग्रे पश्यामः। शनैः शनैः एवमेव आगमिष्यति। 33 व्यञ्जनानि कथं भवन्ति इति वयं पश्यामः। वर्गीयाणि 25, अवर्गीयाणि 8। तो 25 8 कति अभवन्? कवर्ग चवर्ग टवर्ग 33। वर्गीयाणि मध्ये पश्यामः तदा कवर्गः चवर्गः टवर्गः तवर्गः पवर्गश्च। कवर्गे इति पश्यामः तदा क ख ग घ ङ। चवर्गे टवर्गे तवर्गे पवर्गे सम्यक्। इदानीम् अन्तस्थाः चत्वारः ऊष्माणः चत्वारः। यणोऽन्तस्थाः इति सूत्रेण यण प्रत्याहारान्तर्गताः य व र ल। यरलव न हिन्द्याः अनुसारं न य व र ल। ऊष्माणः चत्वारः भवन्ति न श ष स एक बार हम अंतस्थानां पुनः उच्चारणं कुर्मः। य व र ल। ऊष्माणः चत्वारः श ष स अयोगवाहः चत्वारः। लौकिक साहित्ये पूर्वम् अयोगवाहः नामपि गणना भवति स्म। तस्मिन् अनुस्वारः विसर्गः जिह्वामूलीयः पद्मानीयः एते के तस्मिन् विषये पुनः अत्र स्लाइड् निर्मितवान् अस्मि, अनेन द्रष्टुं शक्नुवन्ति। तु अनुस्वारः इत्युक्ते कन् खं चन् टन् तं पम् इत्यादिकं यत्र भवति अस्य रूपं यदि पश्यामः यथा अत्र पकारस्य उपरि यद् बिन्दुः अस्ति तदेव उच्यते अनुस्वारः। अथवा पञ्चमाक्षर मध्ये तु नापि भवितुं शक्नोति। यथा अत्र पङ्कजः इत्यस्य दत्तम् अस्ति तत्र नास्ति न। घण्टा अस्ति तस्मिन्नपि णकारः भवति न। तु एवमेव चञ्चुः तु तत्र ञ भविष्यति। तत्र अनुस्वारस्य एवं पञ्चमाक्षर रूपेण कर्तुं शक्नुमः, किन्तु अत्र अस्ति किम् अनुस्वारः। विसर्गः यथा कः खः सः अत्र रामः कृष्णः मोहनः सोहनः इत्यादिकम्। अत्र विसर्गः इत्यस्मिन्नेव विसर्गः विसर्गः अयोगवाहः जिह्वामूलीयः पद्मानीयः अत्र सर्वत्रापि विसर्गः अस्ति। जिह्वामूलीयः कः भवति? कखाभ्यां प्रागर्ध विसर्ग। तु का खा द्वाभ्यां पूर्वं यदि विसर्गः भवति का और खा के पहले, का के पहले हो अथवा खा के पहले हो, क्या हो? विसर्ग न। इन दोनों के पहले यदि विसर्ग होगा तो उसकी संज्ञा उसको बोलेंगे जिह्वामूलीय और उसका उच्चारण करेंगे अर्ध विसर्गवत न। आधा विसर्ग उच्चारण करना है। यथा रामः गच्छति तो पूर्ण विसर्गः रामः गच्छति। रामः हसति अत्र पूर्ण विसर्गः, किन्तु रामः करोति ककारात् पूर्वं विसर्गः, अतः अर्ध विसर्गवत् उच्चारणं। तर्हि अस्य ज्ञानं कथं भविष्यति? अस्य ज्ञानम् एवं करणीयं यत् भवन्तः यत् वर्णं पृष्ठे भवति, यः वर्णः भवति तस्य अर्ध उच्चारणं कुर्वन्तु। यतः रामः और आधा का उच्चारण कर दीजिए विसर्ग के स्थान पर। रामः करोति, रामः करोति, रामः करोति। किं भविष्यति?
राम करोति रामं करोति हाँ, अनेन स्वयमेव अर्धविसर्गस्य उच्चारणं भविष्यति। अग्रे अस्ति कृष्णः खादति। अत्रापि खकारात् पूर्वं विसर्गः, अतः कृष्ण खादति किं भविष्यति? जीवामूल्ये मध्ये मन्ये सन्देहः न स्यात् भवताम्। अग्रे अस्ति उपद्मानीयः। उपद्मानीये किं भवति? यथा जीवामूल्ये का खा भवति तथैव पफाभ्यां प्रागर्धविसर्ग पूर्वः। पातः पूर्वम् अथवा फातः पूर्वं यदि विसर्गः भवति तो तथैव अत्रापि भवति। रामः पठति, राम पठति, रामः पठति किं भविष्यति? राम पठति। तो एवमेव भवन्तः यदा उच्चारणं नाम उच्चारणं ज्ञानं भवताम् अस्ति, सम्यक् उच्चारयन्ति, न किञ्चित् व्याकरणं न्यूनमपि जानन्ति, तदा किं भविष्यति? अन्यः चिन्तयिष्यति, ओ महोदयः तु बहुज्ञानी अस्ति, जानाति न, अथवा भाषा बहु परिष्कृता शुद्धा। यथा वयं दक्षिणभारतीयानां, यथा अत्र महोदय अस्ति, किं नाम, कृष्णन् महोदय, न तस्याः उच्चारणं यदि भाषां पठितवती वा न पठितवती, किन्तु उच्चारणं दृष्ट्वा ज्ञातुं शक्नुमः यत् बहु सुष्ठु उच्चारणं, सम्यक् उच्चारणम् अस्ति। तु चलन्तु, उपद्मानीयः अभवत्। अधुना संयुक्तवर्णानां विषये वयम् अद्य चिन्तनं कुर्मः। वर्णानाम् उच्चारणं कथं भविष्यति? अयं विषयः स्वस्तनीयः, श्वः वयं पठिष्यामः। क्ष इति अस्ति, तर्हि क योगः श योगः अ इति योजयित्वा क्ष इति भवति। यथा क्षत्रियः, अत्र किमस्ति? क्षत्रिय न, अत्र अस्माकं तु वयं पठितवन्तः, समस्या अस्माकं नास्ति, पूर्वात् वयं पठितवन्तः एवमेव, अतः समस्या भवितुं शक्नोति। किन्तु यदि वयं प्रयत्नं कुर्मः, कृते प्रयत्ने किं न लभेत, एवं सन्ति विचाराः, धीरभगीरथवंशोऽस्माकं वयं तु कृते निर्धाराः। तर्हि एवमेव एतां पङ्क्तिम् उक्त्वा एकस्य महोदयस्य वचनं स्मरामि, यत् एकः महोदयः एकस्यां सङ्गोष्ठ्याम् अहं गतवान् आसं, तु एकः महोदयः उक्तवान्, एषः महोदयः कश्चित् वदन् आसीत्, सर्वेषां गीतानाम् एकां पङ्क्तिं वदति, यथा धीरभगीरथवंशोऽस्माकं वयं तु कृते निर्धाराः, पाठयेम संस्कृतं जगति सर्वमानवान्, पठत संस्कृतं वदत संस्कृतम्, एवमेव सः वदन् भाषणं ददाति स्म। चलतु, सः विषयः भिन्नः। इदानीं संयुक्तवर्णानां विषये वयं पठामः। उच्चारणम् एतेषां किमर्थम्? अत्र संयुक्तवर्णानां विषये येन प्रायः किं भवति, अत्र तु केवलं वर्णानां संयुक्तवर्णविषये दत्तमस्ति। यत्र मात्रा सहितं भवति तत्र बहुत्र अहं दृष्टवान् अस्मि, बहवः अशुद्धं लिखन्ति, वदन्ति, तदर्थमेव कः कस्य वर्णस्य उच्चारणं कीदृशं स्यात् शुद्धं, तदर्थमेव संयुक्तवर्णस्य ज्ञानं भवेत्। इदानीं वयं क्ष इत्यस्य पश्यामः। तर्हि क योगः श योगः अ इति योजयित्वा भवति श, येन क्षत्रियः इति भवति। तदर्थम् आङ्ग्ले किं लिखन्ति? KSH, तदर्थमेव लिखन्ति न, SH इत्यस्य श ककारस्य क। अनन्तरमस्ति ज्ञा। वैदिकाः किं वदन्ति? वैदिकाः तु ज्ञा, हरिः ओं यज्ञेन यज्ञमन्तदेवास्तानि धर्म न इत्यादिकं यत् मन्त्रं ते पठन्ति, तु तत्र ज्ञा इति वदन्ति। ज योगः इकारः, योगः अकारः। तथैव त्र त योगः रकारः, योगः अकारः। द्य अत्र एतस्यैव माघमेलायां, तत्र अस्मिन् प्रयागराजे कुम्भमेलायां महाकुम्भे एकः द्य इति मन्ये शङ्करस्य, भगवतः शङ्करस्य किम् अस्ति? उर्वारुकमिव बन्धनात् आरम्भात् महामृत्युञ्जय मन्त्रः। हाँ, तु आरम्भा पंक्तिः का अस्ति?
ओम त्र्यंबकं यजामहे पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्। तस्मिन् एकस्मिन् स्थाने सः द्या इति लिखितमासीत्, एकस्मिन् स्थाने ध अधद ध। इदानीं कुत्र मा त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्। कुत्रचित् आसीत्, स्मरणे नागच्छति। तु कथनस्य आशयः सः अहं बहु बोधितवान् तम महोदय तत् अशुद्धम अस्ति, सम्यक करोतु, किंतु हमको तो कुछ लग ही नहीं रहा है। यहाँ बस छोटा सा धा में ऊपर गोली लगा देते हैं, इसमें नीचे कर दिए हैं, प्रिंटिंग में त्रुटि हो गई है लग रहा है ना। तो सः न जानाति द्या अस्ति अथवा धा अस्ति। तस्मिन् यदा अस्माकं बोधः न भविष्यति तर्हि वयम् अशुद्धं लिखामः, लेखिष्यामः। अतः ज्ञानं भवेत् वर्णस्य न। यथात्र विद्महे तर्हि अत्र दकारः पश्यन्तु, दकारः अनन्तरं दकारः अर्धम् अस्ति, अतः अत्र अस्मिन्नेव मा इति अस्ति न। हकारः अर्धम्, अतः हकारात् परं किम् अस्ति, अस्मिन्नेव रकारः अस्ति। द यथा शब्दः द्वे न ब्र, तर्हि बकारः रकारः अकारश्च ह्यः, हकारः अर्धः अस्ति, अतः अस्मिन्नेव या, इसी में या जोड़ दिए हैं ना। अब ये जब आप संस्कृत के पुस्तकों को पढ़ेंगे, देखेंगे, उसमें वर्णों का विन्यास देखेंगे तो अपने आप आ जाएगा। खमा इति अस्ति न, यथा विद्महे इति भवति, तर्हि हकारः हकारे एव मकारः अस्ति, अर्धहकारः मकारः अनन्तरम् अकारः। भवन्तः एतत् पश्यन्तु, अहं PDF प्रेषयिष्यामि। इदानीं तेन आधारेण वयं वर्णविच्छेदं कुर्मः, करिष्यामः। एकस्य अहं वदामि, भवन्तः अनन्तरं वदिष्यन्ति। यथा क्षत्रियः इति क योगः श योगः अ योगः त योगः र योगः इकारः, इकारस्य मात्रा, योगः य योगः विसर्गः न। अह स्थाने इत्युक्ते विसर्गः, अह इति न वदामः, विसर्गः। तु क योगः श योगः अ योगः त योगः र योगः इ योगः य योगः विसर्गः। अत्र त्रि बहवः किम लिखन्ति,क्षा लिखे उसके बाद ई की मात्रा बोल देंगे, ई, फिर बोलेंगे त्र ता र इत्यादिकम्, एवं न भवति न। इदानीं शिक्षानायक अग्रिमं वदिष्यति ज्ञानम् इत्यस्य। ज योगः य योगः आ योगः न योगः अ योगः म। अत्र म हलन्त न हलन्त इति वक्तुम् आवश्यकता नास्ति, यतोहि मूलरूपेण व्यञ्जनाः स्वररहिताः भवन्ति। तो मूल इनका यही है, मूल रूप से ही क श त र, तो हलंत बोलने की आवश्यकता है ही नहीं। अग्रे शशांक महोदय त्रिशूलम। त योगः र योगः इ योगः श योगः उ योगः ल योगः अ योगः मकारः मकारः अस्तु अस्तु सम्यक्। हाँ, भवन्तः अनन्तरं योजयित्वा वदन्तु त्रिशूलम्। चलन्तु अग्रे विद्यालयः। बिट्टु कुमारः वदिष्यति। बिट्टु महोदय। योग अ योग इ। बा कहाँ से आ गया भैया? बा कुत्र अस्ति अत्र? विद्यालयः भवति अथवा विद्यालयः? विद्यालयः व योग इ योग ध योग अ न धातु न भविष्यति, धातु न भविष्यति। पार्वती महोदया।
पार्वती महोदय, अन्यः कः वदिष्यति? हस्तम् उत्थापयेत्। अहं वदामि। है ना, ब अधिक ई द अधिक आ अधिक इति अधिकं वदतु, अधिकम्। अधिकं तस्मिन् योगः योगः इति मन्ये समीचीनं भवति न? अधिक इत्यादिक स्थाने योगः इति वदतु। योगः जोड़। आ अधिक आ अधिक ल अधिक अ अधिक य अधिक अह। अह न, विसर्गः। विसर्गः। सम्यक्। पूर्णं किं भविष्यति? विद्यालयः। आरंभे भवन्तः चिन्तयितुं शक्नुवन्ति क्या सिखा रहे हैं, क ख ग घ, बालानां सदृशः। तु आरम्भे एतदेव सम्यक् नागच्छति, तदर्थमेव अस्माकं भाषा अशुद्धा, वयम् अशुद्धं वदामः। तदर्थमेव हर्षदा महोदय, बुद्धिः। ब योगः, अ योगः, उ बा योगः अनन्तरम् आग् न भविष्यति, बु अस्ति न, बुद्धिः। अतः ब योगः उ। द्वितीयम् अस्य उच्चारणमपि उ अस्ति अथवा उ अस्ति? उ अस्ति। ह्रस्व उ। अस्माकं अवधि क्षेत्रे उ इत्युक्ते जब किसी दूसरे को बताना उ, वो क्या है, वह के लिए उ कहते हैं। तो दीर्घम न, ह्रस्वम उ। ब योगः उ। ब योगः उ, योगः ध बुद्ध। उच्चारयन्तु बुद्धिः। अतः पूर्वम दा, जो बड़ा दिख रहा है वो जरूरी नहीं है, वो आधा है वो ना, जो आधा दिख रहा है वो पूर्ण है अत्र ना। अग्रे योगः ध योगः इ योगः विसर्गः। अत्र इहि मध्ये एव दत्तवन्तः, तु विसर्गः पृथक् भविष्यति। अस्तु, सम्यक्, शोभनं। वीरेन्द्र महोदय, ब्राह्मणः। अस्तु, मन्ये हस्तम् उत्थापितवान् एवमेव क्रीडां कर्तुं। महोदय, ब योगः, वदन्तु। ब योगः आ योगः र। अत्र ब्र इति अस्ति न। ब योगः र योगः आ योगः ह योगः अ योगः म योगः अ योगः णकार योगः विसर्गः। सम्यक्, बहु शोभनम्। आहत्य ब्राह्मणः। ब्राह्मणः, सम्यक्, भवान् सम्यक् उच्चारणं कृतवान्। अन्ये किं बहवः किं वदन्ति, ब्राह्मणः। ब्राह्मणः न भवति, हकारः पूर्वम् अस्ति, अतः ब्राह्मणः। ब्राह्मणः इति, ब्राह्मण नहीं, ब्रह्माजी, ब्रह्मा नहीं, ब्रह्मा, ब्रह्मा, हकारः पूर्वं भवति न। भवया ब्रह्माच्युत शंकर प्रभृतिभिः, ब्रह्मा न, ब्रह्मा। तदनन्तरं वदति, महोदय सरस्वती वंदना तो पढ़ रहे हैं, विद्या नहीं आ रही है ना। अब जब आप उसमें ऑयल गलत डाल रहे हैं स्ववाहने तरी कथम चलिष्यति, पेट्रोल की जगह डीजल डाल देंगे तो सम्यक न चलिष्यति ना। अतः यद अस्ति तत् सम्यक स्यात् तस्मिन्। सुरभि महोदय ह्यः वदिष्यति। योगः य योगः अह। अह न, विसर्गः। विसर्गः। आहत्य ह्यः। आहत्य ह्यः। ह्यः, आहत्य इतोपि ह्यः पठिष्यामः। अस्तु, भवत्याः वयं यद् वदति तत् कुर्मः। इतोपि अग्रे स्वराणां विषये अस्ति, इतोपि विस्तरेण
न वयं पठिष्यामः ततः परम् उच्चारणस्थानम् इत्यादिकं। तु अद्य एकवारमहं किञ्चित् विषयः आगतः अतः बोधयामि एतस्य सरस्वतीवन्दना विषये, यतोहि अग्रे भवन्तः वदिष्यन्ति मध्ये मध्ये। तर्हि यथा या कुन्देन्दु, अत्र पश्यन्तु अहं मध्ये मध्ये कुत्र अवधानं दातव्यम। कई बार होता है आप श्लोक जब पढ़ते हैं तो उसको बड़ा वाक्य है तो उसको क्या करेंगे, 2 वर्णों में, 3 वर्णों में अथवा 4 वर्णों में तोड़ लेंगे ना। यथात्र कुंदेन्दु तुषार हार धवला एतावत् एकं वाक्यम् अस्ति। अतः इदानीं महोदयः गन्तुम् इच्छति वा? चलतु। तु अत्र किं कुर्मः, पृथक् कुर्मः। या इति तु पृथक् अस्ति, कुन्देन्दु तुषार हार धवला। या कुन्देन्दु तुषार हार धवला, अनन्तरं या शुभ्रवस्त्रावृता, अत्रापि कर्तुं शक्नुमः एकं, वस्त्रावृता। या वीणावरदण्डमण्डितकरा, तत्र बहु शीघ्रतायाः आवश्यकता नास्ति, शनै शनै पठन्तु, जहां ताकि गड़बड़ी हो आप आगे देख सकें और जल्दी पढ़ दिए। या वीणावरदण्डमण्डितकरा, फिर देखते रहिए, गड़बड़ पढ़ेंगे ना। अतः शनै शनै पठन्तु। अग्रे यद अस्ति तस्, जो आपको पढ़ना है आगे उस पर ध्यान देते रहिए कि क्या है, उच्चारण करते रहिए, अगला वाला वर्ण ध्यान देते रहिए। या वीणावर दण्ड, दण्ड बहवः पठन्ति, दण्ड, दण्ड नास्ति अत्र, दण्ड इति अस्ति। या वीणावर दण्डमण्डितकरा, या श्वेतपद्मासना, पद्मा अत्रापि आगतम्। अब फिर ब्रह्मा नहीं, या ब्रह्माच्युत, ब्रह्मा पे भी रुक सकते हैं, एक और यहाँ पे भी कर सकते हैं। या सांस नहीं लेना है क्योंकि इसका नियम है सभी छंदों का, ठीक। या ब्रह्माच्युत शंकर प्रभृति भीर, भीर तक बोलना है, भी नहीं बोलना है, क्योंकि श्लोक में जो भी समस्त पद हैं, संधियुक्त पद हैं, उनको उसी प्रकार से बोला जाता है। या ब्रह्माच्युत शंकर प्रभृतिभिर देवैः सदा वंदिता, इसमें चाहे तो एक और कर सकते हैं, देवैः सदा, क्योंकि संधियुक्त पद ही जितने अधिक से अधिक संधि हो सकती है उसको करते हैं और उसको वैसे उच्चारण किया जाता है। कई बार होता है लोग अवग्रह का चिन्ह लगा है विद्यालय अस्मिन पढ़ेंगे, विद्यालयेस्मिन पढ़िए या तो अस्मिन विद्यालय, या विद्यालय अस्मिन पृथक पृथक पढ़िए। जब अवग्रह का चिन्ह लगा है तो आप उसमें आ का उच्चारण क्यों कर रहे हैं? बालकोत्र लिखा हुआ है, आप पढ़ेंगे बालको अत्र, अशुद्धम भविष्यति, श्लोके अपि लौकिके अपि। या ब्रह्माच्युत शंकर प्रभृतिभिर देवैः सदा वंदिता, सा मां पातु सरस्वती भगवती निःशेषजाड्यापः, शुक्लां ब्रह्म विचार सार परमा, परमाम न करो तो ना, परमा एव, यहीं पर रुक जाइए, फिर आगे अगले से माद्यां जगद्व्यापिनीम, चूंकि ये इस अगले उसमें आ जाएगा ना, परमाम कर देंगे तो आप पृथक कर दिए, अब जब आ है तो संधि हो जाएगी। अतः शुक्लां ब्रह्म विचार सार परमा माद्यां जगद्व्यापिनीम। बस ज्यादा समय न दीजिए कि लोगों को चिंतित होना पड़े। वीणा पुस्तक धारिणीम अभयदाम जाड्यान्धकारापहाम, मन्ने पाहाम स्थाने पहामिति भवेत्, अशुद्धम अस्ति। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वंदे तां परमेश्वरीं भगवतीं, बहवः किं वदन्ति, वंदे तां परमेश्वरीं भगवतीं, ह्रस्व इकारं योजयन्ति, ह्रस्व इकारः नास्ति, दीर्घ इकारः अस्ति।
वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां विद्याप्रदां शारदाम्। अद्य शान्तिमन्त्रेण वयं समापनं कुर्मः। शिक्षानायक अनन्तरं यस्य प्रश्नः अस्ति सः वक्तुं शक्नोति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखमाप्नुयात्। ॐ शान्ति शान्ति शान्तिः। अत्र इसमें क्या है कि श्लोकेस्मिन् पाठभेदः, अतः दुःखमाप्नुयात् अथवा दुःख भाग भवेत्। दुःख का कोई भागी नहीं होना चाहिए अथवा कोई भी दुख को न प्राप्त करे, आप्नुयात् प्राप्त करे। क्या प्राप्त करे? दुख कहें सोचेंगे दुख ना, आगे माँ कर दी है। कश्चिदपि दुखम माँ आप्नुयात्, कोई भी दुख को न प्राप्त करे, अथवा माँ कश्चित् दुख भाग भवेत्, कश्चिदपि दुःखस्य भागी न भवेत् इति। एतावदेव। अनन्तरं भवन्तां कोऽपि प्रश्नः अस्ति चेत् प्रष्टुं शक्नुवन्ति। शशांक महोदय। महोदय नमो नमः महोदय। श्वः कक्षा भविष्यति वा? श्वः यावत् सूचना नास्ति। प्रथमे प्रायः रविवासरे तु भवति एव। द्वितीयम् अद्य अस्ति किं नाम शनिवासरादेव कक्षारंभः, अतः श्वः एव अवकाशः। दूसरे दिन अवकाश तो फिर लोग आना बंद कर देंगे ना। पता चला सोमवासरे चिन्तयिष्यन्ति अवकाशः। श्वः अहं ध्येयवाक्य शान्तिमन्त्रं वदामि महोदय। अस्तु, ध्येयवाक्य। नगरे नगरे ग्रामे ग्रामे अस्तु, भवतः तर्हि शान्तिमन्त्रं न। अस्तु, एवमेव प्रतिदिनम् एकः जनः तत्र किमपि करिष्यति। तर्हि अद्य एतावदेव। अद्य मन्ये अन्तर्जालीय समस्या आरम्भे काचित् बाधा, कश्चित् कार्यक्रमः भवति सम्यक् न, तत्र दैत्याः आगच्छन्ति बाधाम् उत्पादयितुं। मन्ये अनन्तरं तु न अभवत्, किन्तु आरम्भे एव किञ्चित् सम्यक् न भाति। अन्येषां कस्यचित् प्रश्नः तु नास्ति? किसी का कोई प्रश्न? द्वितीयम् एक मासात् तु कक्षामपि न स्वीकृतवान् आसम् व्यस्तता कारणात्। अन्यस्य कस्यापि कोऽपि प्रश्नः, कापि समस्या, जिज्ञासा? भवान् एतत् कक्षा अपि रेकॉर्डिंग करोति किम्? अद्य तु न जाने अभवत् वा न, प्रायः भवति। प्रायः इतः पूर्वं तु आसीत्। अद्य आरम्भे एव अन्तर्जालीय समस्या, अतः लैव् तु न आसीत्, रिकार्ड् कृतवान् अस्मि, पश्यामि। यदि भविष्यति चेत् प्रेषयिष्यामि। कक्षा करोतु न महोदय, यूट्यूब मध्ये किं प्रेषयतु। 20 दिवसस्य तत्र अस्ति। अस्तु, प्रेषयिष्यामि अहम्। अन्यस्य धन्यवादः। सुनील महोदय नमो नमः। नमो नमः महोदय। कथं सन्ति भवन्तः? सुनील महोदय विदेशे निवसति, तथापि संस्कृते रुचिः अस्ति महोदयस्य। पश्यन्तु, आगच्छति कक्षायाम्। एकवारं कृपया भवन्तः स्वपरिचयं कारयन्तु, अन्येपि अनेन अन्येषामपि ज्ञानं स्यात्। महोदय अहं लण्डन् नगरे निवसामि। किं करोति महोदय? अहम् इन्शुरेन्स् ब्रोकर् अस्मि। अस्तु, कथनस्य आशयः पश्यन्तु, नाम इन्शुरेन्स् इत्यादिकं पालिसी कुर्वन्ति, तथापि महोदयस्य रुचिः संस्कृते अस्ति।
संस्कृतं यदा वदिष्यन्ति तदा इतोपि जनाः आकर्षिताः भविष्यन्ति। तो तत्र किसी के साथ आप संस्कृत में बोल करके कुछ प्रभाव जमाए हैं कि नहीं? कभी कुछ ऐसा हुआ है अनुभव? यदि इस अनुभव अस्ति चेत एक बार हम वदतु। महोदय, अभी हम मंदिर में वो बच्चों को सुभाषितम कराते हैं। अच्छा अच्छा, उत्तमः प्रकल्पः। हाँ, द्वितीयं मम कक्षायां किं भवति, मध्ये मध्ये भवति तत्र पाठनात् अतिरिक्तम, जो पाठ्यक्रम के अतिरिक्त हैं कुछ उनके भी अतिरिक्त भी गतिविधियां होती हैं। जैसे किसी दिन हो गया, आपको कह दिया गया कि आपको 1 मिनट किसी विषय पर बोलना है ना, तब आप जो भी आप विषय अपने स्वेच्छा से या फिर हमारे विषय के अनुसार आप बोल सकते हैं। या फिर किसी दिन आपको कह दिया गया कि सुभाषित सुनाइए, पूर्वं सूचना भविष्यति कदाचित न, तर्हि एकम सुभाषितं सा अर्थम अशुद्धमेव अर्थं वदन्तु, एकस्मिन् दिवसे कथा भविष्यति न, तु कथां श्रावयन्तु। अनंत कथा निर्माणं गत कक्षायां जातम् आसीत्, 1 घंटां यावत् कथा अचलत् किन्तु समाप्ता न अभवत् न, तु एवमेव चलन्तु। तर्हि वयं श्वः मेलिष्यामः, समयेन भवन्तः आगच्छन्तु कृपया। तावत् शुभं मंगलम्।